ओम श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं दोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे षष्टितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् षष्टितमे पाठे तत्र सर्वादौ अस्माभिः सूत्रं पठितं स्थादिष्वभ्यासेन चाभ्यासस्य इति। तत्र सूत्रस्य अर्थः दृष्टः। प्राक्सितात् स्थादिषु अभ्यासेन व्यवाये अपि षत्वं स्यात् इति अर्थः दृष्टः, न तु सुनोत्यादीनाम् इति। ततश्च षत्वं स्यात् नाम येषामेव च अभ्यासस्य न तु सुनोत्यादीनाम् इति नियमार्थं तत्र अभ्यासस्य इति पदस्य ग्रहणं कृतम् इत्यपि अस्माभिः तत्र पठितम्। ततः निशिषधतुः इति रूपद्वये अस्माभिः षत्वं दृष्टम्। तदनन्तरं सेधतेर्गतौ इति सूत्रं पठितम्। तत्र गत्यर्थस्य सेधतेः षत्वं न स्यात् इति सूत्रस्य अर्थः दृष्टः। अतः एव विसेधति इत्यादिषु गत्यर्थकत्वम् अस्ति इति कृत्वा उपसर्गात् परतः विद्यमानस्य आदेशभूतस्य सेधति इत्यस्य सकारस्य षत्वं न भवति, विसेधति इति भवति। तदनन्तरं शिधुशास्त्रे माङ्गल्ये च इति तत्र धातुः पठितः। तत्र शास्त्रं नाम शासनम् इत्युक्तम्। उदित अयं धातुः इति कृत्वा प्रकृते नाम अस्य धातोः परतः बलादेः आर्धधातुकं यद्भवति तस्य विकल्पेन इडपेक्षितः इति कृत्वा तत्र नैव स्वरति सूति सूयति धून्योदितो वा इति सूत्रम् आरब्धं, तत् पठितम् अस्माभिः। सूत्रस्य अर्थः दृष्टः। स्वरत्यादेः ऊदितश्च परस्य वलादेः आर्धधातुकस्य इड्वा स्यात्, नाम विकल्पेन इडागमः भवति इति। सम्यक्। ततः तत्र अग्रे सूत्रम् अस्माभिः पठितं झषस्तथोर्धोधः इति। नाम तदेव लिटि मध्यमपुरुषस्य एकवचने सिषेध थ इत्यवस्थायाम् इडागमः यस्मिन् पक्षे न भवति तस्मिन् पक्षे झषस्तथोर्धोधः इति सूत्रं पठितं। यस्य सूत्रस्य अर्थः दृष्टः। झषः परयोः तथोः धः स्यात्, न तु दधातेः इति। अतः तत्र जष्टुं कृतं। तस्मात् सिषे नैव धत्वमादौ कृतं सिषेधध, नाम थकारस्य धकारः कृतः सिषेध ध इत्यवस्थायां तत्र झलाञ्जषन्ति नैव झलाञ्जषि इत्यनेन धकारस्य धकारः सिषेद्ध इति रूपम्। इटः पक्षे सिषेधिथ इत्यादीनि च रूपाणि तत्र दृष्टानि। तदनन्तरं वलादेः आर्धधातुकं लुटि अपि भवति, अतः सेद्धा सेधिता इत्यादीनि रूपाणि तत्रापि दृष्टानि। लृटि अपि भवति, अतः सेत्स्यति सेधिष्यति इत्यादीनि रूपाणि तत्रापि दृष्टानि। अग्रे इदानीं लुङि अपि भवति इति कृत्वा तत्रापि अवलोक्यन्ते। यतोहि लिट् लुट् लृट् लुङ् लृङ् एते पञ्चलकाराः आर्धधातुकसम्बन्धिनः लकाराः भवन्ति इति कृत्वा अत्र वलादेः नाम आर्धधातुकं यद्वलादिः भवति तत्र विकल्पेन ईडागमः भवति इति भावः। सम्यक्। इदानीं तदेव लुङः विषये अग्रे द्रष्टव्यं वर्तते। तत्र ईडागमविकल्पव्यवस्था किञ्चित्
ज्ञातव्यः वर्तते। यद्यपि ज्ञाता एव ईडागमविकल्पः स्वर्तिसूति इत्यादिसूत्रेणैव, परन्तु क्वचित् तत्र केचन विशेषाः इतोपि वर्तन्ते, तानपि वयं पठिष्यामः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तत्र सिषेध नाम इट् पक्षे आह, सिषेधिथेति, सेद्धेति, लुट्तास् इडभावः, डाटिलोपः, गुणः, धत्वं, जस्त्वं, सेद्धारौ, सेद्धार इत्यादि, सेधितेति, इट्पक्षे रूपं, सेत्स्यति, सेधिष्यतीति, लृटि स्यः, इड्विकल्पः, असैत् सीत् इति, नाम असैत् सीत् इति लुङः प्रयोगः अस्ति। तद्विषये च पठनीयम् अस्ति। एतावान् भागः व्याख्यायाश्च अस्माभिः गते पाठे स्पृष्टः। अयम् अस्माकं क्रमे भुवादिप्रकरणस्य षष्टितमः पाठः प्रवृत्तः। अधुना भुवादिप्रकरणस्य अस्य अस्माकं क्रमे एकषष्टितमः पाठः आरब्धो भवति। अस्मिन् एकषष्टितमे पाठे अग्रे तदेव नाम शिधु शास्त्रे माङ्गल्ये च इत्यस्य लुङि व्यवस्था द्रष्टव्या वर्तते। कथयति व्याख्याता लुङस्तिप् नाम सिद्ध ति। सिद्ध नाम शिधु इति धातुः, न तु शिधगत्याम् इति। इकारलोपः नाम इतश्चेत्यनेन इकारस्य लोपः भवति। सिद्ध त् चिलि इति विकरणप्रत्ययः आगच्छति चिलिलुङ् इत्यनेन। सिच् अग्रे कथयति सिच् नाम चिलेः सिच् इत्यनेन तस्य चिलेः सिजादेशः भवति। अग्रे कथयति इडभावः नाम इडागमस्य अभावः नाम इडागमः तत्र न भवति। सम्यक्। अतः केन स्वर्तिसूति इत्यादिना सूत्रेण यस्मिन् पक्षे इडागमः न भवति तस्मिन् पक्षे इदं चिन्तनं क्रियते। सम्यक्। आं तर्हि का स्थितिः? तत्र अडागमः अपि खलु विधेयः। अ स् त खलु। अस्ति सिचः कथयति इति ईट् अस्ति स्यो पृक्ते इत्यनेन ईडागमः भवति। सम्यक्। अतः तत्र अ सिद्ध स् ईत। सम्यक्। अग्रे कथयति वदवरजहलन्तस्याचः इति वृद्धिः, एतेन वृद्धिः भवति। एवं खलु। असै नाम असि इत्यत्र यः इकारः वर्तते तस्य वृद्धिः ऐकारः आगच्छति। एवं खलु। इत्येव किल। यतोहि प्रकृते असिद्ध सिच् इत्यवस्थायां गुणः आदौ कर्तव्यः वा? नाम पुगन्तलघुपदगुणं विधाय तदनन्तरं वृद्धिः वक्तव्या इत्यस्ति वा? अथवा तत्र गुणं प्रबाध्य साक्षादादौ वृद्धिरेव भवति इति वा? मानव। अतः तदेव अत्र बाध्यबाधकभावः द्रष्टव्यः। तत्र वदव्रजहलन्तस्याचः इति सूत्रं क्व भवति इति द्रष्टव्यं। वदव्रजहलन्तस्याचः सप्तमाध्यायस्य द्वितीयपादस्य तृतीयं सूत्रमस्ति। सम्यक्। पुगन्तलघूपधस्य च इत्यनेन किम् इति सप्तमाध्यायस्य तृतीयपादस्य षड्षष्टितमं सूत्रं वर्तते। अतः इदमेव सूत्रं परतः भवति। एवं खलु। नाम वदव्रजहलन्तस्याचः इत्यस्यापेक्षया तत्र पुगन्तलघुपधस्य इति परतः भवति। परन्तु अत्र पुगन्तलघुपधगुणः प्राप्यते वा? असिद्ध स् इति भवति खलु। सिचः नाम सिच् आर्धधातुसंज्ञकः अस्ति। अतः गुणः प्राप्यते वा? अतः गुणः विधेयः एव। मानव। अतः तत्र
गुणानन्तरं वदवरजहलन्तस्य आचः इत्यनेन वृद्धिः स्यात् इति चिन्तयामि। अस्तु, तर्हि का स्थितिः जाता? असैध सीत्, असैध सीत्, एवं खलु? सीत् अर्थात् सिच् ईट् तिपः त इति च। असैध सीत्, धकारस्य चर्त्वं व्याख्याता कथयति। धकारस्य चर्त्वं, चर्त्वात् धकारस्य स्थाने तकारः आगच्छति इति भावः। असैत् सीत् मेलनेन असैत् सीत् इति रूपं सिद्धं भवति, एवं खलु? इदञ्च इडभावपक्षे रूपं वर्तते इत्यपि स्मर्तव्यं। सम्यक्। अग्रे कथयति। आम्, तर्हि एकवचने रूपं सिद्धं, द्विवचने अस्ति कश्चन विशेषः। तत्र कथयति व्याख्याता, असैधस् ताम् इति स्थिते, एवं खलु? कुतः? अत्र पश्यन्तु, सिद्ध धातुः, ततः तस् प्रत्ययः, तस्य तामादेशः, विकरणप्रत्ययः सिच्, तस्य स्वरितिसूति इत्यनेन इडागमः न भवति, तस्मिन् पक्षे इडागमाभावः, वृद्धिः वद्वरजहलन्तस्य आचः इत्यनेन आदौ पुगुन्दलघुपदगुणः, ततः वृद्धिः असैधसताम् इति अस्ति। कथयति इति स्थिते अपृक्तत्वाभावात् ईडागमाभावात्, ईडागमाभावात् इडभावः, नाम प्रकृते नाम अपृक्तत्वं नास्ति, कस्य? ताम् इत्यस्य। अतः अस्ति सिजो प्रकृते इत्यनेन ईडागमः न भवति, एवं खलु? तदेव कथयति अपृक्तत्वाभावात् ईडागमाभावात् ईडभावाच्च, नाम नैव ईडागमाभावात् इडभावाच्च, इडागमोऽपि न भवति, नाम स्वरितिसूति इत्यनेन प्रकृते इडागमभावपक्षे इदं चिन्तनं क्रियमाणं वर्तते। एतत् कारणद्वयात् कथयति इट ईटि इति सिचः लोपे अप्राप्ते। इट ईटि यत् सूत्रमस्माभिः पूर्वं पठितं, तेन प्रकृते सिचः लोपः न जायमानः अस्ति, सिचः लोपः अप्राप्तः प्रकृते वर्तते, एवं खलु? परन्तु सिचः लोपः अपेक्षितः, यतोहि असैद्धाम् इति रूपं साधनीयम्, एवं खलु? तर्हि तदेव कथयति सिचः लोपे प्राप्ते, तर्हि तत् सूत्रमत्र आरम्भणीयं, येन सिचः लोपः अत्र स्यात्। तदर्थं सूत्रं यदारब्धं तत्प्रति इङ्गितं करोति, झलो झलि सूत्रमारभ्यते, झलो झलि। प्रकृतसूत्रमपि आष्टमिकमेव वर्तते, अष्टमाध्यायस्य द्वितीयपादस्य 26तमं सूत्रमस्ति। तत्र झलः इति एकं पदं भवति, झलि इति च अपरं पदं भवति। झलः इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। झलि इति सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। सम्यक्। किं किम् अत्र अनुवर्तते तत् द्रष्टव्यं। व्याख्याता कथयति झलिति पञ्चमी, अनन्तरं कथयति संयोगान्तस्य लोपः इत्यतः लोपः इति रात्सस्य इत्यतः सस्य इति च अनुवर्तते। रात्सस्य इत्यस्मात् सस्य इत्यस्यापि अनुवर्तनं भवति। तदाह झलः परस्य, नाम सूत्रार्थं कथयति, मूले पश्यामः। झलः परस्य सस्य लोपः स्यात् झलि। झल् वर्णात् परतः यदि सकारः वर्तते, सः सिचः सकारः अत्र लब्धः वर्तते, नाम प्रकृत उदाहरणे तस्य लोपः भवति कदा? यदा तस्मात् सकारात् परतः झल् भवति तदा एव। सम्यक्। ततः रूपं सिद्ध्यति असैद्धाम् इति। तदेव पुनः कथयन्नस्ति, असैधसताम् इति स्थिते सलोपे। एषा एव स्थितिः आरम्भे अपि दर्शिता खलु एतेन। अतः असैधसताम् इति स्थिते सलोपे, नाम सकारस्य लोपः भवति धत्वे, नाम असैध इत्यत्र यः धक् नैव ताम्, नाम सकारस्य लोपानन्तरं ताम् इत्यस्य यः तकारः वर्तते तस्य धत्वं केन? झषस्तथोर्धोधः, जष्ट्वे,
नाम झलाञ्जर्चषि इत्यनेन धकारस्य दकारः असैदधाम् असैद्धाम् इति रूपम् इति भावः। सम्यक्। बहुवचने असैत्सुः इति भवति। कथं रूपसिद्धिः? तत्र तदेव असैध सिच् झि झस्य उस् असैध असैध स उस् असैध सुस् असैध सुस् चर्त्वेन धकारस्य स्थाने तकारः असैत् सुस् सस्य ऋत्वे विसर्गः सति असैत्सुः इति रूपं सिद्धं भवति। सम्यक्। मध्यमपुरुषस्य एकवचने असैत्सीः असैद्धम् असैद्ध द्विवचने असैद्धं बहुवचने असैद्ध असैत्सीः इत्यत्र सिप् भवति। सम्यक्। उत्तमपुरुषस्य एकवचने असैत्सं तत्र लेखनदोषः किञ्चित् मूले जातः वर्तते। तत्र असत्सीः इति जातं वर्तते। तत्र ऐकारः योजने असैत्सीः असैद्धम् असैद्ध इत्यत्रापि ऐकारः स्फुटः नास्ति। तत्र ऐकारः सम्यक्तया स्थापनीयः। असैद्ध मध्यमपुरुषस्य बहुवचने इत्यर्थः। उत्तमपुरुषस्य एकवचने अपि ऐकारः वदव्रजहलन्तस्य आचः इत्यनेन यः ऐकारः श्रूयते सः स्फुटतया न दृश्यमानः वर्तते। यदि भवतां पुस्तके एते दोषाः न सन्ति तर्हि तु क्लेशः नास्ति। मोतिलाल् बनारसीदासतः यत् प्रकाशनं तत्र एते क्लेशाः दृश्यन्ते। तत्र असैत्सम् इति अमादेशः भवति। अन्या प्रक्रिया पूर्वदेव वर्तते। द्विवचने असैत्स्व बहुवचने असैत्स्म इति भवति। एवं खलु। तर्हि इडभावपक्षे इमानि रूपाणि भवन्ति। अग्रे कथयति पक्षे इति मूले कथयति खलु। व्याख्याता कथयति इट् पक्षे इत्यर्थः। नाम इट् पक्षे कथं रूपाणि कथयति असैधीत् असैधिष्टाम् इत्यादि कथयति। असैधीत् कथयति इट् इति सलोपः। प्रथमपुरुषस्य एकवचने सलोपः भवति असैधीत् कथयति। नेट् इति वृद्धिप्रतिषेधः लघुपदगुणः इति। एवं खलु। नेटि इत्यनेन तत्र वृद्धेः निषेधः पूर्वं यः अस्माभिः पठितः। एवं किल। अतः तत्र पठितं खलु इडादौ सिचि प्रागुक्तं न स्यात्। इडागमपक्षे नेटि इति निषेधः प्रवर्तते एव। यतोहि अत्र विद्यमानः सिच् इट् सहितः वर्तते। अतः तत्र वृद्धेः नाम वदव्रजहलन्तस्य आचः इत्यनेन प्राप्यमाणा या वृद्धिः भवति तस्याः वृद्धेः निषेधः अत्र उच्यते। सम्यक्। लघुपदगुणः नाम लघुपदगुणः च तत्र भवति। अतः असेधीत् इति रूपं सिद्धं भवति। एकं रूपं मूले द्वितीयमपि दत्तम् असेधिष्टां तसः तामादेशे सति पूर्ववद् असेधिष्टां बहुवचने असेधिषुः। एवं खलु। ततः नाम असेधिषु नाम तद् झेर्जुस् इत्यादिकं भवति। वा न वा। तत्र झेर्जुस् इति यद्वर्तते तद् एवम् अतिषुः नाम आतिषुः इति रूपं बहुवचने साधितं खलु अस्माभिः। पूर्वम् अतधातोः लुङः झिः तस्य जुश्च भवति। सम्यक् इत्यस्ति। अस्तु। ततः असैधिषुः नाम एकवारं रूपाणि इट् पक्षे अपि वदामः। असैधीत् क्षन्तव्यः असेधीत् असेधिष्टाम् असेधिषुः असेधीः असेधिष्टम् असेधिष्ट उत्तमपुरुषे असेधिषम् असेधिष्व असेधिष्म एवं रीत्या लुङि अपि द्विविधानि रूपाणि अत्र भवन्ति। सम्यक्। ततः प्रकृते अग्रे लकारः भवति लृङ् लकारः तस्य रूपाणि अत्र न दत्तानि परन्तु तत्रापि द्विविधानि रूपाणि एव भविष्यन्ति। इडभावपक्षे असेत्स्यत् असेत्स्यताम् असेत्स्यन्
एवं खलु असेत्स्यः असेत्स्यतम् असेत्स्यत असेत्स्यम् असेत्स्याव असेत्स्याम इति लृङि रूपाणि इडभावपक्षे इटः पक्षे तत्र असेधिष्यत् असेधिष्यताम् असेधिष्यन् असेधिष्यः असेधिष्यतम् असेधिष्यत असेधिष्यम् असेधिष्याव असेधिष्याम एवं रीत्या तत्र रूपाणि भवन्ति इति ज्ञातव्यम्। सम्यक्। ततः एतावान् विशेषः शिधु कत्याम् इति धातोः विषये भवति। अतः इतः अग्रेपि यत्र यत्र ऊदितधातुः अस्माभिः अवलोकयिष्यते तत्र तत्र विकल्पेन ईडागमाव्यवस्था अस्माभिः स्मर्तव्या भविष्यति। सम्यक्। अस्तु। अग्रे अग्रिमः धातुः यः मूले पठितः तत्प्रति इङ्गितं करोति। व्याख्याता कथयति खादृ इति। मूले उक्तमस्ति खलु खादृभक्षणे इति। कथयति अत्र ऋदित्वं नाग्लोपि इत्याद्यर्थम् इत्यतः इति अभिप्रेत्य आह ऋकारः इत् इति। नाम प्रकृते ऋवर्णः इति संज्ञकः वर्तते। तस्य फलम् अणौचङ्ग्योपधाया ह्रस्वः इति ह्रस्वस्य निषेधः भवतु नाग्लोपिशा सुहृदिताम् इत्यनेन सूत्रेण तत्र ऋदिताम् अपि ग्रहणं कृतं वर्तते। अतः तदर्थं तत्र तत्र धातुषु ऋदित्करणं क्रियते। तस्य च फलम् अग्रिमप्रकरणेषु अस्माभिः स्फुटं ज्ञास्यते। यदा तानि सूत्राणि पठितानि भविष्यन्ति। नाग्लोपिशा सुहृदिताम् इति वा अथवा तदेव अणौचङ्ग्योपधाया ह्रस्वः इति च। आम्, तर्हि तस्य मूले नाम खादृभक्षणे भक्षणार्थकधातोः रूपद्वयं मूले दत्तं वर्तते। किं खादति चखाद अन्यानि च रूपाणि वयं वदामः। तत्र लटि खादति खादतः खादन्ति खादसि खादथः खादथ खादामि खादावः खादामः इत्येवं रीत्या रूपाणि। लिटि रूपं मूले दत्तं वर्तते चखाद एवं खलु खाद खाद अ खा खाद अ ख खाद अ एवं किल। तस्य स्थाने खकारस्य चर्त्वेन आदौ तत्र कुहोश्चुः इति भवति खलु। कुहोश्चु इत्यनेन चुत्वेन छकारः आगच्छति। तस्य स्थाने चर्त्वेन चकारः आगच्छति। तत् च खाद अ एवं किल। अतः तत्र चखाद चखादतुः चखादुः चखादिथ चखादथुः चखाद चखाद चखदिव चखदिम एवं रीत्या लिटि अत्र रूपाणि ज्ञेयानि। अग्रे कः लकारः लुट् खादिता खादितारौ खादितारः खादितासि खादितास्थः खादितास्थ खादितास्मि खादितास्वः खादितास्मः। लृट् खादिष्यति खादिष्यतः खादिष्यन्ति खादिष्यसि खादिष्यथः खादिष्यथ खादिष्यामि खादिष्यावः खादिष्यामः। ततः लोट् खादतु खादतात् खादतां खादन्तु खाद खादतात् खादतं खादत खादानि खादाव खादाम। लङ् अखादत् अखादताम् अखादन् अखादः अखादतम् अखादत अखादम् अखाद अखादाव अखादाम। लिङ् अर्थात् विधिलिङ् खादेत् खादेयातां खादेर् क्षन्तव्य खादेत् खादेतां खादेयुः खादेः खादे खादेतं बहुवचने खादेत खादेयं खादेव खादेम। आशीर्लिङ्गि खाद्यात् खाद्यास्तां खाद्यासुः खाद्याः खाद्यास्तं खाद्यास्त खाद्यासं खाद्यास्व खाद्यास्म एवं खलु। तदनन्तरं लुङि तत्र अखादीत् अखादिष्टाम् अखादिषुः अखादीः अखादिष्टम् अखादिष्ट अखादिशम् अखादिष्व अखादिष्म इमानि रूपाणि च तत्र लुङ्लकारे भवन्ति।
लृङ्लकारे अखादिष्यत् अखादिष्यत् अखादिष्यताम् अखादिष्यन् अखादिष्यः अखादिष्यतम् अखादिष्यत अखादिष्यम् अखादिष्याव अखादिष्याम इमानि च रूपाणि लृङ्लकारे भवन्ति इति खादधातुः। अग्रे धातुः कश्चन वर्तते, खद इति धातुः। सम्यक्। तत्र खाद इति धातुः सुदृष्टः एव। खद इत्यपि धातुः वर्तते, अर्थभेदः परन्तु वर्तते। एवं किल? तत्र कथयति खदस्थैर्ये हिंसायाञ्च इति। तत्र अयं धातुः स्थैर्यार्थे भवति, हिंसार्थे अपि भवति। स्थै इत्यत्रापि ऐकारः सम्यक्तया स्थापनीयः। अस्तु, कथयति स्थैर्यं स्थिरीभवनम् इत्युच्यते। नाम स्थिरता, अविचालिता। कथयति णलि अजन्तत्वाभावात् अचोण्यणिति इति वृद्धेः अप्राप्तौ। सम्यक्। नाम तत्र अचोण्यणिति वृद्धे नाम णलि अजन्तत्वाभावात्, णलि परतः अजन्तत्वं न भवति। णल् इत्यस्य णलि परतः अजन्तत्वं न भवति। णलि परतः सति अजन्तत्वं न भवति। कस्य? खदधातोः। सम्यक्। अतः तत्र अचोण्यणिति इत्यनेन वृद्धिः न प्राप्यते। कस्य? खकारोत्तरवर्ती यः अकारः वर्तते तस्य वृद्धिः अपेक्षिता। तस्य स्थाने आ इति अपेक्षितः। क्व? लिटि। यद्यपि अत्र लटः रूपाणि आदौ वक्तव्यानि, एवं खलु? तानि च सरलानि एव। कथं रूपाणि तत्र? तदेव मूले एकं रूपं दत्तं, खदति इति। तत्र ततः पूर्वं मूले अन्योपि विचारः कृतः। किं? स्थैर्ये अकर्मकः, नाम हिंसायाम् अयं सकर्मकः वर्तते, स्थैर्यार्थे तु अकर्मकः वर्तते। सम्यक्। आं, ततः खदति इति एकं रूपं मूले प्रदत्तं वर्तते। तत्सम्बन्धीनि रूपाणि सकृत् वदामः, ततः एव अग्रिमविचारं प्रविशामः। आं, तर्हि खदति खदतः खदन्ति, खदसि खदथः खदत्थ, खदामि खदाव खदामि खदावः खदामः, एवं रीत्या रूपाणि भवन्ति। ततः तत्र नाम लिट् लकारे प्रकृते चखाद चखदतुः चखदुः इत्यादीनि रूपाणि एव अपेक्षितानि वर्तन्ते। तत्र चखाद इत्यत्र खकारात् परतः आ इति वर्णः एव अपेक्षितः, चखद इति न भवति। एवं खलु? तदर्थं तत्र तदेव कथयन्नस्ति। नाम णलि अजन्तत्वाभावात्, नाम णलि परतः खदधातोः अजन्तत्वं तु नास्ति। तत्र अकारः यः श्रूयते सः तु अनुनासिकत्वात् लुप्यते। खद् इति दकारान्तः एव अयं धातुः। एवं खलु? अतः तत्र तदेव नाम णलि अजन्तत्वाभावात्, नाम णलि परतः प्रकृते अजन्तत्वं न लभ्यते इति कृत्वा अचोण्यणिति इत्यनेन वृद्धिः न भवति। यतोहि अचोण्यणिति इत्यनेन अजन्तस्य एव अङ्गस्य वृद्धिः विधीयते। इदं तु अजन्तत्वं न भजते। अतः अत्र विद्यमानस्य खकारोत्तरवर्तिनः अकारस्य वृद्धिः नाम आरूपेण परिवर्तनम् अचोण्यणिति इत्यनेन कर्तुं न शक्यते। तदेव कथयति इति वृद्धेः अप्राप्तौ, नाम अत्र वृद्धिः प्राप्ता न वर्तते। सम्यक्। वृद्धेः अप्राप्तौ सूत्रं तत्र उच्यते। किम्? अत उपधायाः तत्तत्प्रकरणे सन्दर्भानुरोधेन असकृत् इदं सूत्रम् अस्माभिः श्रुतं वर्तते, परन्तु पठ्यते अत्र। साप्तमिकमिदं सूत्रं भवति, द्वितीयपादस्य षोडशोत्तरशततमम् इदं सूत्रं। समीचीनं। तत्र कथयति किं कथयति चेत् वृद्धिः स्यात् इति। नाम आदौ अस्य पदच्छेदः द्रष्टव्यः। अतः इति एकं पदं वर्तते। इदं च पदं
षष्ठ्यन्तं वर्तते, षष्ठीविभक्तेः एकवचनान्तं भवति। उपधायाः इति षष्ठ्यन्तम् इत्यपि षष्ठ्यन्तमेव पदं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। आहत्य द्वे पदे अस्मिन् सूत्रे वर्तेते। सम्यक् कथयति वृद्धिः स्यात् नाम मूले उक्तं खलु उपधायाः अतः वृद्धिः स्यात् नाम वृद्धिः इति अर्थः कुतः लब्धः इति चेत् कथयति व्याख्याता मृजेर्वृद्धिः इत्यतः तदनुवृत्तेः इति भावः। नाम मृजेर्वृद्धिः वृद्धिः एतदनन्तरं विसर्गः अपि योजनीयः तत्र व्याख्यायां। मृजेर्वृद्धिः इत्यतः नाम अस्मात् सूत्रात् वृद्धिः इति पदम् अत्र अनुवर्तते। एवं खलु कथयति ङितिणिति च इत्यपि उक्तं खलु सूत्रार्थं यदा पश्यामः उपधायाः अतः वृद्धिः स्यात् नाम उपधावर्णः यः अकारः वर्तते अरूपः उपधावर्णः यः वर्तते अथवा अकाररूपः यः उपधावर्णः वर्तते तस्य उपधावर्णस्य वृद्धिः भवति कदा ङितिणिति च प्रत्यये परतः नाम ङित् अथवा णित् प्रत्ययः यदा परतः भवति तदा। सम्यक् अतः कथयति अचोण्यणिति इत्यतः तदनुवृत्तिरिति भावः नाम ङितिणिति इति अर्थः कुतः लब्धः अचोण्यणिति तत्र ङिति इति पदस्य अयमेव अर्थः किं ङितिणिति ततः अत्र तस्य पदस्य अनुवर्तनं भवति इति भावः। सम्यक् तर्हि का स्थितिः जाता नाम धातुः कः स्वीकृतः अस्माभिः खद् इति ततः लिट् प्रत्ययः तस्य स्थाने णलादेशः तस्य च अ इति अवशिष्यते। सम्यक् अतः खद् अ इति तत्र लभ्यते। खद् अ इत्यवस्थायां तत्र उपधावर्णः यः वर्तते अकारः तस्य वृद्धिः भवति खाद् अ इत्येव सिद्धं भवति अत्रापि नाम लिटि अपि खाद् इति एव धातोः रूपम् आयाति वृद्धेः विधानानन्तरं। सम्यक् खाद खाद अ ख खाद अ च खाद अ चखाद इति रूपं भवति। तत्र व्याख्याता कथयति एत्वाभ्यासलोपौ तु अत्र न भवतः प्रकृते खद् इति धातोः एव आदुदित्वादिकं विधाय तदनन्तरम् एत्वाभ्यासलोपः अत्र भवेत्। खेदे इति रूपं खेद इति रूपं स्यात् इति चेत् तथा न भवति। कुतः एत्वाभ्यासलोपो तु अत्र न भवति कुतः पित्व अकित्वात् पित्वस्य इति स्यात् प्रायः पाठः लुप्तः वर्तते। पित्वस्य अकित्वात् यतोहि अणल् कस्य स्थाने विहितः पितः स्थाने विहितः पितः स्थाने अणल् विहितः वर्तते इति कृत्वा स्थानिपदभावेन अणल् अपि पित्त वर्तते। अतः अपित् च अकित्वं न भजते। क्व उक्तम् असंयोगात् लिट्कित् इत्युक्तं खलु असंयोगात् परतः यः अपित् लिट् वर्तते सः एव कित् भवति। एवं खलु यः तु पित् लिट् वर्तते सः कित् न भवति। अतः अत्र किद्वद्भावः न भवति। किद्वद्भावः न भवति इति कृत्वा कित् परकत्वं न लभ्यते। यच्च अपेक्षितं भवति कस्मै तत्र असंयोगात् लिट्कित् इति क्षन्तव्यः तत्र एत्वाभ्यासलोपविधायकाय सूत्राय किं तद् अत एकहलमध्यनादेशादेर्लिठि इत्यस्मै सूत्राय कित् परकत्वम् अपेक्षितं किल्लिट् परतः अपेक्षितः तत्तु अत्र नास्ति। कुतः यतोहि अणलः पित्वमपि स्थानिपदभावेन वर्तते। कथयति पित्वस्य अकित्वात् तत्र स्य इति योजनीयं। यदि भवतां हस्ते एतादृशः पाठः लुप्तः अस्ति तर्हि यदि सम्यक् अस्ति पाठः तर्हि तु क्लेशो नास्ति। कथयति पित्वस्य अकित्वात् आदेशादित्वात् नाम प्रकृते आदेशादित्वात् चापि आदेशादित्वमपि वर्तते। खकारस्य स्थाने च रूपेण आदेशः भवति खलु आदेशादित्वात् तदपेक्षया वृद्धेः परत्वात् नाम प्रकृते वृद्धेः परत्वाच्च त्रीणि कारणानि वर्तन्ते अत्र यत्वाभ्यासलोपस्य अप्रवृत्त्यर्थम्। एकं तु परतः कित् न लभ्यते कित् लिट् न लभ्यते अपि च आदेशादित्वम् अत्र वर्तते तत्र तु अनादेशादिरेव अपेक्षितं भवति।
क्व अत एकः मध्ये इति प्रकृते आदेशादित्वं वर्तते नाम खद इति धातुः वर्तते तत्र खकारस्य चकारादेशः जायते। तृतीयं च कारणम् अत एकलमध्यनादेशादेष्टिति इति सूत्रापेक्षया इदं वृद्धिविधानम् अत उपधायाः इति वृद्धिविधानं परत्वं भजते, परतः प्रवर्तते। वृद्धिः यदि आदौ प्रवृत्ता तर्हि तत्र असंयुक्तः मध्यस्थः अकारः एव न लभ्यते। अतः बहूनि कारणानि अत्र वक्तुं शक्यन्ते यैः कारणैः प्रकृते एत्वाभ्यासलोपौ न प्रवर्तेते इति भावः। सम्यक्। एवं तर्हि चखाद चखदतुः चखदुः सम्यक् मध्यमपुरुषे चखादिथ चखदथुः चखदुः एवं किल। उत्तमपुरुषस्य एकवचने कश्चन विशेषः उच्यमानः वर्तते। तत्र एवं चखाद चखदतुः नैव चखदतुः इति न भवति, चखादतुः इत्येव। सत्यं सत्यं मया अशुद्धानि रूपाणि उक्तानि, पुनः वदामि। चखाद चखादतुः चखादुः, चखादिथ चखादथुः एवं चखादिथ चखादथुः चखाद एवं खलु। इदानीम् अग्रे प्रकृते प्रकृते चखादतुः इत्यादीनि एव रूपाणि किल। मूले किमपि दत्तं वा? खद इत्यस्य चखाद इति एकं रूपं प्रदत्तं, द्विवचनस्य रूपं तु न दत्तं। द्विवचने तत्र चखादतुः इत्यस्यैव खलु प्रवृत्तिः। यतोहि वृद्धेः विधानानन्तरं पुनः तस्य ह्रस्वत्वं तु न भवति खलु, वा न वा? परन्तु अत्र अवगन्तव्यं, सत्यं सत्यं सत्यम्, अत्र अवधानं कर्तव्यं। चखदतुः इत्यादीनि एव रूपाणि शुद्धानि। कुतः? यतोहि वृद्धिः तु प्रकृते ङिति परतः एव खलु, तच्च प्रथमाविभक्तिः एकवचने एव लभ्यते इति अत्र किञ्चित् सूक्ष्मा बुद्धिः कर्तव्या। पुनः वदामि, यः तु खादृधातुः वर्तते तत्र तु चखादतुः चखाद चखादतुः चखादुः सर्वत्र खा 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 नाम आकारसहितः एव खकारः श्रोष्यते। परन्तु प्रकृते तु तत्र नाम प्रथमपुरुषस्य एकवचने अथवा यत्र णित् परतः वर्तते तत्रैव वृद्धियुक्तं रूपं नान्यत्र, एवं खलु। परस्मैपदानां णलथुसु स्थलणल्वमाः, णल् इति आदेशः द्वयोः स्थाने एव लिटः भवति, लिटः स्थाने स्थलद्वये एव भवति। क्व? प्रथमपुरुषस्य एकवचने तत्रापि णल् भवति, उत्तमपुरुषस्य एकवचने तत्रापि मिपः स्थाने णलादेशः विधीयते, एवं खलु। अण इति आदेशः णल्वमाः, णल् इत्येव आदेशः। परस्मैपदानां णलथुसु स्थलथुसणल्वमाः इति। अतः णित् परतः नाम अतोपधायाः इत्यस्य कृते ङित् अथवा णित् परतः अपेक्षितः। अतः खदधातोः लिटि णित् परकत्वं केवले उत्तमपुरुषे प्रथमपुरुषे एकवचने उत्तमपुरुषे एकवचने च एव लभ्यते। अतः अन्यत्र तु खद इत्येव भवति। अतः पुनः वदामि रूपाणि, चखाद चखदतुः चखदुः इत्येव शुद्धं। मध्यमपुरुषे अपि णित्परकत्वं नास्ति, अतः ह्रस्वत्वेनैव श्रवणं भविष्यति। चखदिथ चखदथुः चखद इति सम्यक् चखद इत्येव भविष्यति, यतोहि निमित्ताभावे वृद्धिर्न भवति। उत्तमपुरुषे एकवचने अस्ति तत्र कश्चन विशेषः, तत्र चखाद इत्यपि भविष्यति चखद इत्यपि भविष्यति, परन्तु तदर्थं वृद्धेः विकल्पः अस्माभिः अत्र अन्वेष्टव्यः। अस्तु, वृद्धेः विकल्पः न,
तत्र णिद्वद्भावस्य विकल्पः वक्ष्यते अग्रिमसूत्रेण। तस्मात् णिद्वद्भावस्य विकल्पे सति वृद्धेः अपि विकल्पः स्वतः एव तत्र सिद्धो भवति। तदिदं च सर्वं कथम् इति अग्रिमसूत्रं पठित्वा अस्माकं स्पष्टं भविष्यति। सम्यक्। ततः अग्रे अत्र सूत्रं पठ्यते। तच्च सूत्रम् इत्थं वर्तते। अणलुत्तमो वा इत्यस्ति। प्रकृते त्रीणि पदानि सन्ति। अणल् इति एकं पदं वर्तते। प्रथमाविभक्तेः एकवचने इदं पदं भवति। उत्तमः इति च प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तमेव भवति। वा इति च अव्ययपदं भवति। सम्यक्। आम्, अग्रे कथयति। व्याख्याता कथयति णित् स्यात्। नाम सूत्रार्थः उक्तः खलु, पश्यन्तु। उत्तमः णल् वा णित् स्यात्। नाम उत्तमपुरुषे णल् एकत्रैव आगच्छति खलु, एकवचने एव। सः णल् वा नाम विकल्पेन णिद्वद्भावं प्राप्नोति इति भावः। विकल्पेन तस्य णित्वं भवति इति। सम्यक्। ततः अग्रे कथयति। नाम प्रकृते णित् इति अर्थः कुतः? णित् इति तत्र अर्थः कुतः लभ्यते अथवा णित् इति पदं कुतः लभ्यते इति चेत् कथयति। गोतोणित् इत्यतस्तदनुवृत्तेरिति भावः। गोतोणित् इत्यस्मात् तत् अनुवर्तते। एवं खलु। यतोहि अचुण्यणिति इत्यतः तु सम्भवः नास्ति। यतोहि अचुण्यणिति इति तु सप्तमाध्यायस्य द्वितीयपादे सूत्रं भवति। इदं तु अत उपधायाः इति तु नैव सत्यं नैव। णलुत्तमो वा इति तु सूत्रं प्रथमे पादे भवति। सम्यक्। अतः अचुण्यणिति इत्यत्र तु सम्बन्धः एव नास्ति। अतः तत्र यदा अष्टाध्यायीं पश्यामः गोतोणित् इति सूत्रं भवति। तस्मात् णित् इत्यनुवर्तते। सम्यक्। आम्, तर्हि किं जातं? सूत्रार्थः कः? उत्तमः णल् वा णित् स्यात्। नाम उत्तमपुरुषस्य यः णल् सः विकल्पेन णित् भवति। तर्हि स्पष्टमस्ति। अतोपधायाः इत्यस्य प्रवृत्तिः णित्वपक्षे एव भविष्यति, णित्वाभावपक्षे न भविष्यति। सम्यक्। कथयति चखाद चखदेति। मूले रूपद्वयं दत्तं खलु। चखाद चखद, तत्र कथयति णित्वे उपधावृद्धिः इति। नाम प्रकृते यदा णलः णित्वं विधीयते तस्मिन् णित्वपक्षे अतोपधायाः इत्यस्य प्रवृत्तिः भवति। अतः चखाद इति प्रथमपुरुषस्य एकवचनवदेव रूपाणि भवन्ति। तदभावेन नाम यस्मिन् पक्षे णिद्वद्भावः एव नास्ति तर्हि निमित्ताभावे नैमित्तिकस्याप्यपायः भवति। निमित्ताभावे सति तत्र उपधावृद्धिरपि न भवति। एवं खलु। इत्यस्ति कश्चन विशेषः। एवं तर्हि प्रकृते लिटः रूपेषु अस्माभिः विशेषः दृष्टः। इदानीं लुटः रूपाणि पश्यामः। तत्र कथं रूपाणि? आम्, खदिता, खदितारौ, खदितारः। यद्यपि इमानि लुटः रूपाणि मूले न प्रदत्तानि, मूले साक्षात् अग्रे लुङः एव चर्चा क्रियमाणा वर्तते। ततः पूर्वं परिवर्तनविशेषः अथवा अन्यः कश्चन विशेषः नास्ति इति कृत्वा तानि रूपाणि अत्र न दत्तानि वर्तन्ते। सम्यक्। अतः तत्र तदेव नाम लुटि रूपाणि खदिता, खदितारौ, खदितारः। खदितासि, खदितास्थः, खदितास्थ, खदितास्मि, खदितास्वः, खदितास्मः। ततः लृट् खदिष्यति, खदिष्यतः, खदिष्यन्ति, खदिष्यसि, खदिष्यतः, खदिष्यथः, खदिष्यथ, खदिष्यामि, खदिष्यावः, खदिष्यामः। सम्यक्। लोटि खदतु, खदतात्, खदतां, खदन्तु, खदतात्, खदतं, खदता, खदानि, खदाव, खदाम। लङि अखदत्, अखदताम्, अखदन्, अखदः, अखदतम्, अखद, अखदम्, अखदाव, अखदाम। एवं रीत्या लङि। विधिलिङि खदेत्, खदेतां, खदेयुः। सम्यक्। खदेः, खदेतं, खदेत, खदेयं, खदेव, खदेम। आशीर्लिङि खद्यात्, खद्यास्तां, खद्यासुः। खद्याः, खद्यास्तं, खद्यास्त, खद्यासं, खद्यास्व, खद्यास्म। एवं रीत्या आशीर्लिङि च रूपाणि अत्र अवगन्तव्यानि।
सम्यक्। तदनन्तरं तत्र अग्रे लकारः भवति लुङ् लकारः, तस्य विषये कश्चन विशेषः अत्र उच्यमानः वर्तते। तत्र वृद्धिविकल्पः वक्तव्यः, परन्तु तदर्थं सूत्रं पठनीयं वर्तते। इतः पूर्वं यत् तत्र अस्माभिः रूपद्वयं विकल्पेन दृष्टं, क्व सिधधातोः, तत्र तु इडागमस्य विकल्पः आसीत्। अयञ्च विकल्पः अधुना वृद्धेः विकल्पः वर्तते। सोऽपि लुङः एव विषयः आसीत्, अयमपि लुङ एव विषयः वर्तते। अतः तत्सर्वम् अग्रे उत्तरोत्तरं स्मर्तव्यम्। आं, तर्हि सूत्रम् अस्ति, व्याख्याता इङ्गितं करोति, अतो हलादेः, तत्सूत्रं समग्रं मूले द्रष्टुं शक्यते। अतो हलादेर्लघोः इति। सम्यक्। तत्र अतः इति पञ्चमी नैव, पञ्चमी न स्यात्, षष्ठी एव अस्ति। षष्ठीविभक्तेः एकवचनान्तं भवति। हलादेः इति अपि षष्ठ्यन्तं भवति, लघोः इत्यपि षष्ठ्यन्तं, त्रीणि अपि पदानि षष्ठ्यन्तानि वर्तन्ते। तत्र हल् आदिः यस्य सः हलादिः तस्य हलादेः, एवं रीत्या बहुव्रीहिसमासः अत्र उच्यते। सम्यक्। तत्र आम्, किं किम् अनुवर्तते, व्याख्याता कथयति सिचिवृद्धिः परस्मैपदेषु इत्यनुवर्तते। नेटि इत्यस्मात् ईटि ऊर्णोतेर्विभाषा इत्यतः विभाषा इति च, नाम इमाः अत्र अनुवृत्तयः अथवा इमानि अनुवृत्तितया लब्धानि पदानि अत्र वर्तन्ते। अतः सूत्रार्थः तदाह हलादेरिति कथयति। सूत्रार्थं पश्यन्तु, हलादेः लघोः वनव अकारस्य, नाम हलादिः यः धातुः वर्तते तस्य यः लघुः अकारः, तस्य अकारस्य कथयति इडादौ परस्मैपदे परे, इडादौ परस्मैपदपरे, नाम यदा तादृशः परस्मैपदसंज्ञकः प्रत्ययः परतः भवति यस्य इडागमः विहितः भवति, तथा वा न खलु, न खलु, तथा न। इडादौ परस्मैपदे परे सिचि, इडादौ इति विशेषणं सिचि इत्यस्य वर्तते, परस्मैपदे परे इत्यस्य नास्ति। परस्मैपदे परे इत्यपि सिचि इत्यस्य एव विशेषणं वर्तते। नाम परस्मैपदसंज्ञके प्रत्यये परतः यः सिच् वर्तते, नाम परस्मैपदसंज्ञकात् प्रत्ययात् पूर्वं यः सिच् वर्तते तस्य सिचः, स च सिच् कीदृशः, इडादिः यदा भवति तादृशे इडादौ सिचि परतः हलादेः लघोः अकारस्य वृद्धिर्वा स्यात्, विकल्पेन वृद्धिः भवति इति भावः। सम्यक्। अतः प्रकृते अयं सूत्रार्थः अतो हलादेर्लघोः इत्यस्य अस्माभिः बुद्धौ स्थापनीयः। सम्यक्। ततः अग्रे रूपद्वयम् अखादीत् अखदीत् इति। सम्यक्। व्याख्याता कथयति हलात् हलादि अङ्गावयवस्य इत्यर्थः, नाम हलादि यद् अङ्गं वर्तते तस्य अवयवभूतस्य, एवं खलु, लघोः अकारस्य, हलादेर्लघोः अकारस्य इडादौ सिचि, नाम परस्मैपदे परतः यत् सिच् वर्तते तादृश इडादौ सिचि परतः विकल्पेन वृद्धिः भवति। कथयति आदिग्रहणं स्पष्टार्थं, नाम आदिग्रहणं तु स्पष्टार्थं वर्तते। कुतः, हलः परस्य इत्येव सिद्धेः, नाम हलः इति ग्रहणे कृते एव आदिग्रहणं प्रकृते नाम अनपेक्षितं नापेक्षितं, तथापि स्पष्टप्रतिपत्त्यर्थं सूत्रकारेण आदिग्रहणं कृतम् इत्येव अत्र उच्यते। सम्यक्। ततः प्रकृते रूपद्वयं भवति, अखादीत् अखदीत्। कथयति वृद्धौ तदभावे च इट ईटि इति सिज्लोपः,
इति रूपद्वयं भवति। सम्यक्। अखादीत् अखदीत् इति इडादिसिच् परतः वर्तते। अन्यां प्रक्रियां वयं जानीमः, पूर्वं पठिता वर्तते। अतः रूपद्वयम् अखादीत् अखदीत्। सम्यक्। तर्हि व्याख्याता कथयन् अखादिष्टाम् अखदिष्टाम् इत्यादीनि रूपाणि अत्र भवन्ति। तर्हि वयम् आदौ अत्र वृद्धिपक्षे रूपं वदामः। अखादीत् अखादिष्टाम् अखादिषुः अखादीः अखादिष्टम् अखादिष्टा अखादिशम् अखादिष्व अखादिष्म। अधुना वृद्ध्यभावपक्षे रूपं वदामः। अखदीत् अखदिष्टम् एवं खलु। अखदीत् अखदिष्टम् अखदीत् अखदिष्टाम् अखदिषुः अखदीः अखदिष्टम् अखदिष्ट अखदिशम् अखदिष्व अखदिष्म। एवं रीत्या अत्र सर्वाणि रूपाणि अस्माभिः ज्ञेयानि। सम्यक्। इति कश्चन खदधातोः व्याजेन काचित् व्यवस्था, किञ्चन व्यवस्थाद्वयम् अत्र बोधितम्। णलुत्तमो वा इति अतो हलादेर्लघोः इति च। सम्यक्। ततः तत्र अग्रे अग्रिमः धातुः अधुना पठ्यते। अयं खदधातुः अत्र अस्माभिः सम्पादितः। 50तमः अयं धातुः आसीत्। अधुना 51तमं धातुं पठामः। व्याख्याता तत्र इङ्गितं करोति बदेति। परन्तु इतः पूर्वं खदधातोः आशीलिङ्गलकारस्यापि रूपं वक्तव्यं खलु, नैव लृङ्लकारस्यापि रूपं वक्तव्यं खलु इति चेत् अखदिष्यत् अखदिष्यताम् अखदिष्यन् अखदिष्यः अखदिष्यतम् अखदिष्यत अखदिष्यम् अखदिष्याव अखदिष्याम। एवम् इमानि रूपाणि तत्र अपि च ज्ञेयानि। सम्यक्। अधुना अग्रिमं तत्र धातुं प्रति आगच्छामः। तत्र कथयति व्याख्याता इङ्गितं करोति बदेति। मूले पश्यन्तु। बदस्थैर्ये स्थैर्यं स्थिरीभवनम्। अस्थिरं स्थिरं भवति स्थिरीभवति खलु। स्थिरीभवनं कथयति पवर्गीयादिरिति। मूले उक्तं पवर्गीयादिः। पवर्गादिः एष अपवर्गीय नाम पवर्गीयः वर्णः अत्र अस्य धातोः आदिः वर्तते इति कथयति व्याख्याता। इतोपि स्पष्टीकुर्वन् कथयन् अस्ति पवर्गतृतीयादिरित्यर्थः। थकारस्य उपरि रेफः स्थापनीयः। यदि अयं दोषः भवतां टीकायाम् अस्ति तर्हि सम्यक् कर्तव्यम्। अस्तु। पवर्गतृतीयादिरित्यर्थः। अस्तु। थकारात् पूर्वं सः रेफः इत्यर्थः इत्यत्र। उपरि नाम तद् ऊर्ध्वभागे दृश्यते, अतः तथा उच्यते। अस्तु। मुद्राराक्षसं तद् अस्ति। यद्यपि अत्र एव अत्रत्यः विषयः सः नास्ति। अत्र तु भिन्ना एव धारा प्रवहति। यदि भवतां पुस्तके मुद्रादोषः नास्ति, मुद्रणदोषः नास्ति, तर्हि तु क्लेशः नास्ति। सम्यक्। तर्हि नाम पवर्गतृतीयः बकारः वर्तते। तदादिः अयं धातुः वर्तते इति भावः। सम्यक्। अग्रे कथयति न तु दन्त्योष्ठ्यादिः इति भावः। एवं खलु। पवर्गतृतीयादिः अयं वर्तते, परन्तु दन्त्योष्ठ्यादिस्तु नास्ति। सम्यक्। इति चेत् तत्र अग्रे रूपाणि द्रष्टव्यानि सन्ति। मूले एकं रूपं दत्तं लटि बदति। कथं रूपाणि? बदति बदतः बदन्ति बदसि बदथः बदथ बदामि बदाव बदाम बदावः बदामः। सम्यक्। ततः बबाद कथयति अत उपधायाः इति वृद्धिः। नाम लणल् परतः वर्तते, अतः वृद्धिः भवति। सम्यक्। अतः बबाद बेदतुः इत्यस्य द्विवचने तत्र पश्यन्तु किं कथयति अभ्यासजस्त्वेन आदेशादित्वेपि जस्त्वस्य वैरूप्यापादकत्वाभावात् एत्वाभ्यासलोपौ इति भावः। नाम प्रकृते बकारस्य स्थाने अभ्यासे चर्च इत्यनेन जष्टं कृतं चेदपि बकारः एव लभ्यते।
एतादृशः आदेशः तु अत एकलमध्येन आदेशादेर् लिटि इत्यत्र नैव परिगण्यते। प्रकृते तु तत्र अनादेशादेः इति निषेधः न प्रवर्तते। अतः एत्वाभ्यासलोपौ भवितुम् अर्हत एव। सम्यक्। तर्हि एकवचने एत्वाभ्यासलोपः कुतः न जातः? बेद इति रूपं कुतः न जातम् इति चेत् तत्र उच्यते बबाद इत्यत्र तु पित्वेन कित्वाभावात् एत्वाभ्यासलोपौ न इति। एवं खलु? बबाद इत्यत्र तु पित्वेन नाम पित्वं वर्तते तत्र, अतः कित्परकत्वं न लभ्यते इति कृत्वा। एवं खलु? यतोहि अपित् लिट् कित् सम्पाद्यते असंयोगाल् लिट् कित् इत्यनेन। पित् यः वर्तते तस्य कित्वं कर्तुं न शक्यते। सम्यक्। कथयति कित्वाभावात् एत्वाभ्यासलोपौ न। अतः एत्वाभ्यासलोपौ अपि अत्र न भवतः एकवचने, द्विवचनादौ तु भवतः। अतः तत्र बबाद इति। ततः द्विवचने बेदतुः, बहुवचने बेदुः इति रूपं। मध्यमपुरुषस्य एकवचने पित् परकत्वम् अस्ति खलु? तर्हि कथम् अत्र एत्वाभ्यासलोपौ कथञ्च बेदिथ इति रूपं तत् कथयति। बेदिथ इत्यत्र अकित्वे अपि नाम कित्वं नास्ति चेदपि थरिचसेटि इति एत्वाभ्यासलोपौ नाम थरिचसेटि इति सूत्रं तत्र अनुपदं नाम अत एकलमध्येन आदेशादेर् लिटि इति सूत्रसमनन्तरमेव थलिचसेटि इति सूत्रं पठितम्। अतः अत्र सेटि थलि परतः थलिचसेटि इत्यनेन एत्वाभ्यासलोपौ भवतः। अतः तत्र द्विवचने बेद् मध्यमपुरुषस्य एकवचने बेदिथ इति रूपं भवति। बेदिथ बेदथुः बेदा। सम्यक्। एवं खलु? अतः तत्र मध्यमपुरुषः अपि सिद्धः। अग्रे कथयति अथ उत्तमपुरुषणलि नाम उत्तमपुरुषे णल् प्रत्ययः भवति खलु? कथयति णोत्तमो वा इति णित्वविकल्पात् उपधावृद्धिविकल्पः इत्यतः आह। नाम तत्र णलुत्तमो वा इत्यनेन उपधावृद्धिविकल्पो भवति। अतः बबाद बबद इति रूपद्वयं भवति इति भावः। बेदिव बेदिम। सम्यक्। आं तर्हि एकवारं रूपाणि वदामः किं? पुनः बबाद बेदतुः बेदुः, बेदिथ बेदथुः बेद, बबाद बबद बेदिव बेदिम। एवं रीत्या अत्र त्रिषु पुरुषेषु रूपाणि अस्माभिः लिटि ज्ञेयानि। सम्यक्। अग्रे मूले अपि लुङः रूपम् उक्तं, व्याख्यात्रापि तत्रैव विमर्शः कृतः। अस्माभिः मध्ये अन्ये ये लकाराः वर्तन्ते तत्सम्बन्धीनि रूपाणि अपि अत्र वक्तव्यानि। प्रकृते अग्रिमः लकारः भवति कः? लुट्। कथं रूपाणि? बदिता बदितारो बदितारः, बदितासि बदितास्थः बदितास्थः, बदितास्मि बदितास्वः बदितास्मः। लृटि बदिष्यति बदिष्यतः बदिष्यन्ति, बदिष्यसि बदिष्यतः बदिष्यतः, बदिष्यामि बदिष्यावः बदिष्यामः। लोट् बदतु बदतात् बदतां बदन्तु, बद बदतात् बदतं बदत, बदानि बदाव बदाम। लङ् अबदत अबदत् अबदताम् अबदन्, अबदः अबदतम् अबदत, अबदम् अबदाव अबदाम। लिङ् बदेत् बदेतां बदेयुः, बदेः बदेतं बदेत, बदेयं बदेव बदेम। आशीर्लिङ् बद्यात् बद्यास्तां बद्यासुः, बद्याः बद्यास्तं बद्यास्त, बद्याः बद्यास्तं बद्यास्त, बद्यासं बद्यास्व बद्यास्म। एवम् आशीर्लिङ्गि च रूपाणि अत्र अवगन्तव्यानि। इदानीं लुङः विषये अग्रे चर्चां कुर्वन्नस्ति तत्र ग्रन्थकारः। सम्यक्। तच्च वयम् अग्रिमे पाठे पठिष्यामः। लुङः लृङः च रूपाणि अग्रिमे पाठे वदिष्यामः। अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंहृतिं प्रति नीयते। अत्रैव वयं मङ्गलं कुर्मः।
श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र भुवादिप्रकरणस्यास्य अस्माकं क्रमे अयम् 61तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।